श्रीनारायणकवचम् राजोवाच यया गुप्तः सहस्राक्षः सवान् रिपुसैनिकान् क्रीडन्निव विनिर्चित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रु येन गुप्तो जयन् मृधे श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रा यानुपृच्छते नारायणाख्यं वर्माः अतिहैकमना ृणु विश्वरूप उवाच धोपा नृपाणिराचम्य स पवित्र उदङ्मुखः कृतस्त्वाङ्करन्यासो मन्त्राभ्याम् वाद्यतः शुजिः नारायणमयं वर्म सन्नहेद्भय आगते आदयोर्जानुमोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि भिन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसे हृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये ऋणकारं शिखया दिशे वेकारं नेत्रयो कापरम् सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद् बुधः सविसर्गम् फडन्तम् तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानम् परमम् ध्यायेत् विद्या तेजस्तपो मूर्तिमिमम् मन्त्र मुदा हरे हरिर्विग्दध्यान् मम सर्वरक्षाम् न्यस्तान्ध्रिपद्महापतयेन्द्र पृष्ठे दरारि चर्मासिकेषु चाप पाशान्द गुणोष्टबाहु जलेषु मां रक्षतु मत्स्य मूर्तिर् यादोगणेभ्यो वरुणस्य पाशात्थलेषु माया वटुवा वामनोप्यात् त्रिविक्रमः वतु विश्वरूपः दुर्गेष्वटव्या जिमुखादिषु प्रभु पाया नृसिंहो सुरयूथ विमुञ्चतो यस्य महाटहासं दिशो विनेदुर्नपतं गर्भाः रक्ष माध्वनियज्ञकल्पः स्वदनुष्ठयो वराह रामो त्रिकूटेश्वथ विप्रभासे सलक्ष्मणोऽप्याद्भरताग्रजोऽस्मान् मामुग्रधर्मा दखिला प्रमादान् नारायणः दत्त्वस्त्वयोगा दधयोगनाथः पायात् गुणेशः कपिलकर्मबन्धात् सनत् कुमारो वतु कामदेवाद्धयशीर्षा थिदेव हेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर् मां निरया दशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाधयादृषभो निर्जितात्मा यज्ञश्च लोकादताञ्जनान्तात् बलो गणाक्रोध वशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्कि कलिकालमलात्प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गत्व शक्तिर् मध्यन्दिने विष्णु ररिद्रपाणिः देवोऽपराह्णे मधुहोऽग्रधन्वा सायं त्रिधा मा वधु माधवो मां दोषे ऋषिकेश उतार्धरा पतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशो सिधरो जनार्दनः दामोदरो व्याप्तनुसन्ध्यम् प्रभाते विश्वेश्वरो चक्रं युगान्ता नलति मनेऽपि भ्रमत् समन्तात् भगवत् प्रयुक्तं दन्दग्धिदन्द्यरिसेन्यमाशु कक्षं यथा वात् सखो हुताशः गदेशनिस्पर्शनविस् लिङ्गे निष्पिण्डि निष्पिण्ड्यचित प्रियासि ऊष्माण्डवयना यक् यक्षरक्षो भूतग्रहाश्चूर्णयश्चूर्णयारि श्चुर्णया, त्वं यातु धान प्रमथ शाच विप्रग्रह भूरदृष्टिन् दरेन्द्रविद्रावयकृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन् छिन्धि चक्षूंषि चर्मन् क्षत चन्द्रच्छादय द्विषामघोनाम् हर पाप चक्षुषाम् इयन्नो ग्रहेभ्यो भू नृभ्य एव च सरीसृपेभ्यो दंष्टिभ्यो भूतेभ्यो ोऽभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तना अत्र यान्तु संशयम् सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो भश्चन्दो मयप्रभुः रक्षत्व शेष कृभ्यो विश्वनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः पान्तु पार्षद यथा हि भगवानेव वस्तुतः सदसच्च यत्सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानाम् विकल्परहितः स्वयम् भूषणायुधलिङ्गाख्या ते शक्तिः त्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दीक्षूर्ध्वमधः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन त्वतेजसाग्रस्त समस्त मघवन् निदमाख्यातं वर्मनारायणात्मकम् विजेष्यस्यञ्जसा येन दनुषितोऽसुरयूथपान् एतद्धारय माणस्तु यम् पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् तस्य विद्यां धारयतो भवेत् राजतस्यो ग्रहादिभ्यो व्याघ्रादिभ्यश्च कर् इचित् इमाम् विद्याम् पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वा सा मरुधन्वनि तस्योपरिविमानेन कदा ययविचित्र रथः स्त्रीभिर्भृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो यवाक्षिरा सबालखिल्यवचना दस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्याम् स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य या इदम् शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एताम् विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्य बुभुजे विनिर्जित्य मृधे सुरान् श्रीमद्भागवत महापुराणे पारमहंस्याम् संहितायाम् षष्ठस्कन्धे नारायण वर्म नामाष्टमोऽध्यायः